ओंकाराबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदम् मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वं अस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं। बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराणं दशमस्कन्ध द्वादशोऽध्याय। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरुर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरः रसिका भुवि भावुकाः। श्रीशुक उवाच अघासुरोद्धार क्वचित् वनसाय मनोदधप्रजात् प्रातः समुत्थाय वयस्य वत्सपान् प्रबोधयन् शृङ्गरवेण चारुणा विनिर्गतो वत्सपुरः सरोहरिः। तेनैव साकं पृथुकाः सहस्रशः स्निग्धा सुशिग्वेत्र विषाणवेणव स्वान् स्वान् सहस्रो परिसंख्यान्वितान् वत्सान् पुरस्कृत्य विनिर्जजुर्मुदा। कृष्णवत्सैः संख्यतैर्जुथीकृत्य स्ववत्सकान् चारयन्तोर्भिलीलाभिः द्विजहुस्तत्र तत्र। फलप्रबालस्तवकः सुमनः पित्सधातुभिः काचगुञ्जामणिस्वर्ण भूषिताप्यभूषयन् मुष्णन्तोऽन्योन्यसिकादीन् ज्ञाता नाराचरेति क्षिपुः। तत्रत्याश्च पुनर्दूरात् अन्तः सन्तश्च पुनर्दहुः। मुष्णन्तोऽन्योन्यसिकादीन् ज्ञाता नाराच चिक्षिपुः।
तत्रत्याश्च पुनर्दूराद्धसन्तश्च पुनर्ददुः यदि दूरं गतः कृष्णो वनशोभेक्षणायतम् अहं पूर्वम् इति संस्पृश्य रेमिरे केचित् वेणून् वादयन्तो ध्वन्तशृङ्गाणि केचन केचित् भृङ्गैः प्रगायन्त पूजन्त कोकिलैः परेः विछायाभिः प्रधावन्तो गच्छन्त साधुहंसकैः बकैरुपविशन्तश्च नृत्यन्तश्च कलापिभिः विकर्षन्त किशबालान् रोहन्तश्च तद्रुद्रुमान् विकुर्वन्तश्च तैः साकं प्लवन्तश्च पलाशिषु साकं भेकैर्विलङ्घन्तः सरित्प्रस्रवसम्प्लुता विहसन्तः प्रतीच्छाया सपन्तश्च प्रतिस्वनान् इत्थं सतां ब्रह्मसुखानुभूत्या दास्यं गतानां परदैवतेन मायाश्रितानां नरदारकेण साकं बीजहृतपुण्यपुञ्जा यत्पादपां सुर्बहुजन्मकृच्छतो धृतात्मभियोगिभिरवलभ्य स एव ददृक् विषयः स्वयं स्थितः किं वर्ण्यते दृष्टमतो रजोकसाम् अथाभनामाभ्यपतन् वासुरः तेषां सुखक्रीडनवीक्षणाक्षमः नित्यं जगन्तर्निजजीवितेप्तसुभि पीतामृतैरप्यमरैः प्रतीक्षते दृष्टार्भकान् कृष्णमुखानघासुरः कंसान् शिष्टः सबलिका बुकानुजः अहं तु मे सोदरनाशकृत्तयो द्वयोर्मनैममैनं सबलं हनिष्ये एते यदा मत्सुहृदोस्तिलापः कुतस्तथा नष्टसमावृजौ गस प्राणे गते भस्मशुकानुचिन्ता प्रजासवः प्राणभृतो विजेते इति व्यवस्था जगरं बृहद्वपुः स योजनायां महाद्रीपीवरं धृत्वाद्भुतं व्यात्तगुहाननं तदा पथि व्यसेते रसनाशयाखलः धराधरस्थो जलदोत्तरस्थो दर्जाननान्तो गिरिशृङ्गदंष्टः ध्वन्तान्तरास्यो वितताध्वजो पुरुषानिलश्वासतवेक्षणस्न दृष्ट्वा तं तादृशं सर्वे मत्वा वृन्दावनश्रियं व्यात्ता जगरतुण्डेन युत्प्रेक्ष्यन्ते स्म लीलया अहो मित्राणि गदत सप्तकूटं पुरस्थितम् अस्मत् संग्रसन व्यात्त व्याळतुण्डायते रवा सत्यं अर्ककरारक्त मुत्तराह नुवद्घनम् अधराह नुवत् क्रोध तत्प्रतीक्षाय अरुणम् प्रतिस्पर्धेते शुक्रिभ्यां सव्यासव्येन गोदरे तुङ्गशृङ्गालयोप्यत्याहं तद्दंस्त्रीसां विष्टपश्यत आश्रुतायां मार्गोऽयं रसनां प्रतिगर्जति येषाम् अन्तर्गतं ध्वन्तम् एतत् अप्यन्तराननम् दावोष्ण खरवोतोऽयं श्वासवत् भाति पश्यत तद्दग्ध सप्तदुर्गन्धो गन्तरामि सगन्धवत् अस्मान् किमत्र ग्रसिता निविष्टा नयं तथा चेत् बकवद्विनुङ्ख्यति क्षणादनेनेति बकार्जुसन्मुखं विक्षुन्धसन्तः करताडनैर्जुजुः इत्थं मिथो तथ्यं मज्जज्ञभासितं श्रुत्वा विचिन्त्य मृषा मृषायते रोक्षो विदित्वाखिलभूतभुस्थितः स्वानां निरुद्धं भगवान् मनो ददे तावत् प्रविष्टास्तस्योदरान्तरं परं न गिर्नः शिशवसवत्सा
प्रतीक्षमाणेन बकारिवेशनं हतः सुकान्तस्मरणेन रक्षसा तान् वीक्ष्य कृष्ण सकलाभयप्रदो तन्नन्यनाथान् सकरादवच्युतान् दीनांश्च मृत्युर्जठराग्निघासान् घृणार्जितो दृष्टकृतेन विस्मितः कृत्यं किमत्रास्य खलस्य जीवनं न वा अमीशं च सतीं विहिंसनं द्वयं कथं स्यादिति संविचिन्त्य तज्ज्ञात्वा विस्सन्त तुण्डं अशेषदृग्घरी तदा घनच्छदा देव भयाद्धाहीति चुकृषु जहृसूर्ये च कंसाद्यः कौणोपास्तघबान्धवः तच्छ्रुत्वा भगवान् कृष्णः स्वव्ययः सार्वभत्सकं चूर्णे चिकीर्षरात्मानं तरसा बभृते गले ततोऽतिकायश्च निरुद्धमार्गिणो युद्गिर्नं दृष्टे भ्रमतस्थितस्ततः पूर्णन्तरङ्गे पवनो निरुद्धो मूर्ध्रन् विनिष्पश्च विनिर्गतो बहिः तेनैव सर्वेषु बहिर्गतेषु प्राणेषु भक्तान् सुहृदपरेतान् दृष्ट्वा स्वयोत्थाप्य तदण्डितः पुनः भक्तान् मुकुन्दो भगवान् विनिर्जजो पीनाह्यैहोगत्थितमद्भुतं महत् ज्योतिःस्वधाम्ना ज्वलयद्दिशो दश प्रतीक्ष्य खेवे स्थितमेशं निर्गमं विवेश तस्मिन् विशतां दिवौकसाम् ततोऽतिहृष्टः स्वकृतो कृतार्हणं पुष्पैः सुराः अप्सरश्च नर्तनैः गीतैः सुगावाद्यधराश्च वाद्यकैः स्तवैश्च विप्राः जयनिः स्वनैर्गणः तद्भूतस्तोत्र सुवाद्यगीतिका जयादिनैकोत्सवमङ्गलस्वनान् श्रुत्वा स्वधाम्नं त्यजागतवीरा दृष्ट्वा महिषश्च जगाम विस्मयम् राजन्नाजगरं चर्म शुष्कं वृन्दावनद्भुतं व्रजपशौ बहुतीर्थं बभूवाक्रीडत गौवरम् एतत् कौमारजं कर्म हरेरात्मा हि मोक्षणं मृत्युः पौगण्डके बाला दृष्टोर्चुर्विस्मिता व्रजे नैतत् विचित्रं मनुजार्भमायिन परावराणां परमस्य वेधस अघोऽपि जस्पर्शन धौतपातक प्रापात्मसाम्यं त्वसतां सुदुर्लभम् सकृज्जतङ्गः प्रतिमान्तराहिता मनो वै भागवतीं ददुगतिं स एव नित्यात्मसुखानुभूत्यभिः बुद्धस्तमायोऽन्तर्गत हि किं पुनः सुत उवाच इत्थं द्विजाजादवदेवदत्तः श्रुत्वा स्वरातुश्चरितं विचित्रं पप्रच्छ भूयोऽपि तदेव पुण्यं वयास किं जन्ये गृहेत चेता राजोवाच ब्रह्मन् कालान्तरकृतं तत्कालीनं कथं भवेत् यत्कौमारे हरिकृतं जगुः पौण्डकगैर्वकान् तद्ब्रूहि मे महायोगिन् परं कौतूहलं गुरु नूनं एतद्धरेरेव माया भवति नान्यथा वयं धन्यतमः लोके गुरोऽपि क्षत्रबन्धव यत्पिबामो मुहुस्तत्त्वः पुण्यं कृष्णकथामृतम् सुत उवाच इत्थं स्म पृष्ठ सतुवादरायणि तत्स्मारितानन्तहृदाक्लेन्द्रिय पृष्ठात् पुनर्लब्ध बहिर्दृशिः शनैः प्रत्याहतं भागवतोत्तमोत्तमम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे 12 अध्यायः भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।